यं रविसन्न च महाग्रहं छायायं गर्भसंभृतं वन्दे भक्त्यायं शनिश्चरमहाग्राय नमो नमः ग्रहराज शनिश्चरमाग्राय स्थाने सन्तुष्टं वरदोऽहं राहु महाग्रहं को चिन्ता करिके फुलधरं ओं कण्डकण्डापुरहन्ति पुरुषं परस्परिवान ध्रुवे प्रतन्नो सहस्रणं हतन्नैचं राहु महाग्राय नमो नमः राहु महाग्राय स्थाने सन्तुष्टं वरदोऽहं केतु महाग्रह को चिंता करिके फुलधरं ब्रह्मा मुरारे त्रिपुरान्तकारे भानो ससेमो मितन बुधश्च गुरुश्च शुक्रं शनिराहुकेतवं सर्वे ग्रहासां त्रिकरा भवन्तु। आदित्यदि नवग्रह महाग्राय केतु महाग्राय स्थाने सन्तुष्टं वरदो भव। मुण्डमाले जुवार हुव मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देवं परिपूर्णं ददस्तु मे। ग्रहराज शनिश्चरमाग्राय नमः राहु महाग्राय नमः केतु महाग्राय नमः नवग्रह महाग्राय भक्तर मनस्कामना मनोभीष्ट पूर्ण करन्तु। मीडिया पतिया। ए।